चतुर्थ सर्गस्य अष्टमः यः श्लोकः तस्य अर्थः पूर्वं प्रतिपादितः। काव्यमपि एकं शिक्षणमेव वर्तते, शिक्षणविधिः अस्ति काव्यं। काव्यमाध्यमेन ये सुकुमारमतयः परिश्रमभीरवः भवन्ति ते शिक्षन्ते। अत्र सत्यं प्रियं कृत्वा उपस्थाप्यते। एकं कटुसत्यं भवति, किन्तु कटुसत्यमपि अत्र प्रियं कृत्वा उपस्थाप्यते। नीतेः यः मार्गः अस्ति न, सत्यं ब्रूयात् प्रियं ब्रूयात्। तो सत्यं प्रियं कृत्वा ब्रूयात् तदेव काव्यं करोति। तो सत्यत्वेन काव्यं हितं साधयति, प्रियत्वेन आनन्दयति। अतएव उक्तं वर्तते हितं मनोहारि च दुर्लभम्। तो काव्यस्य एषा वस्तुतः परिभाषा वर्तते, यद् हितकारी भवति वचनम् और यच्च मनोहारि भवति प्रियं भवति तदेव वस्तुतः काव्यम् अस्ति। तो महाकवि कालिदासः अष्टमेन राजा शिक्षितः कि राजा किं कुर्यात्, तो दंड्यान दंडयेतेव और अदंड्यान न दंडयेत्, दंड्यान न मुंचेत राजा, अदंड्यान दंडयन राजा, दंड्यान चैवाप्यदंडयन। तो यह राजा दंड्यान न दंडयति और अदंड्यांश्च दंडयति स राजा नरकं याति, स राजा निरन्तरम् अपमानितः भवति। अतएव दंडः रघोः कीदृशः आसीत्, तत्र युक्तः इति विशेषणं दत्तं वर्तते कि युक्तदण्डः स आसीत्, युक्तः दण्डः यस्य सः। तो दंडे युक्तत्वं कथम आगच्छति, किं नाम युक्तत्वम् अस्ति दंडे। तत्र शास्त्रसम्मतत्वम् एव युक्तत्वं वर्तते कि नीतिशास्त्रे अपराधाः वर्णिताः कि के अपराधाः भवन्ति, तेषाम् अपराधानां कृते दण्डः निर्धारितः अस्ति कि अस्य अपराधस्य अयं दण्डः, अस्य अपराधस्य अयं दण्डः। तो यस्य अपराधस्य कृते यः दण्डः निर्धारितः वर्तते स एव दण्डः राज्ञां दातव्यः। तो युक्तत्वं तत्र अस्ति, युक्तिः अस्ति अस्मिन् नीति युक्तः दण्डः। तो युक्तिः मतलब प्रमाणम्। तो प्रमाणसम्मतः दण्डः यः वर्तते स एव अनुसरणीयः प्रशासकेन राज्ञाम् इति अशिक्षि कालिदासेन अनेन अष्टमेन पद्येन। अग्रे उक्तं मंदोत्कंठाः कृतास्तेन गुणाधिकतया फलेन सहकारस्य पुष्पोद्गम इव प्रजा। तो मंद उत्कंठा कृता तेन गुणाधिकतया, गुण अधिकतया गुरौ फलेन सहकारस्य पुष्प उद्गम इव प्रजा। अत्र तो क्रियापदं वर्तते, कृताः इति क्रियापदं वर्तते, तो प्रत्ययान्तम् एतत् अस्ति। तर्हि कृताः सम्पादिताः साधिताः। के साधिताः के कृताः, तर्हि अस्ति प्रजा।
प्रजा शब्दस्य अर्थः भवति सन्ततिः एवं जनः। प्रजा स्यात् सन्ततौ जने। प्रजा शब्दः बहुवचनान्तः एव भवति। तर्हि एक वचनान्तम् अपि प्रयोगः एक वचनान्तः अपि प्रयोगः लभ्यते, किन्तु बहुवचनत्वेनैव कोशे प्रयोगः लभ्यते। स जनसमूहवाचकः, जनतावाचकः। तत् प्रजाः जनाः कृताः। तज्जनाः प्रजाः किं कृताः? किमपि वाक्यं यद् भवति न, तत्र एकम् उद्देश्यं भवति। उद्देश्य भागः एकः भवति, अपरः भवति विधेय भागः। तो यावान् अंशः श्रोत्रा पूर्वमेव ज्ञातः भवति, सोऽंशः भवति उद्देश्यः, ससिद्धः उच्यते। और यावान् अंशस्तु प्रयुज्यमानात् वाक्यादेव प्रतीयते, सोऽंशः भवति विधेयः भवति। यथा एकं वाक्यं मया उक्तम् उच्यते, रामः वेदं पठति। एतत् वाक्यं भवद्भिः श्रुतं, भवतां बोधः जातः रामकर्तृकं वेदकर्मकं पठनं भवति इति जातम्। पुनः द्वितीयं वाक्यं यत् मया उच्यते, रामः व्याकरणं पठति। अस्मिन् मदीये द्वितीये वाक्ये नवीनः पदार्थः कः वर्तते? व्याकरणं। तो व्याकरणम् एव वस्तुतः विधेयं वर्तते। पठनांशः यः अस्ति स तु पूर्ववाक्यादेव अवबुद्धः, रामपदार्थोऽपि पूर्वमेव अवबुद्धः। तो व्याकरणम् इत्येव विधेयं वर्तते। काव्यप्रकार वेदं पठति, इस वाक्य में उद्देश्य विधेय नहीं होता ना, उसमें उद्देश्य विधेय होगा कि ये वाक्य जब हम प्रयोग कर रहे हैं तो आप कोई पूछा होगा हमको कि राम क्या कर रहा है, तो वो जिस समय हमें पूछा तो जितना अंश वो जान रहा है कि राम भी है, उसने हमें पूछा होगा कि राम क्या पढ़ता है। तो वो यदि पूछा होगा तो राम वेदम पठति, तो वेद ही विधेय हो जाएगा। और यदि वो पूछ दे हमको कि राम क्या करता है, तो हम कहते हैं कि राम वेद पढ़ता है, तो वेद पठन विधेय हो जाएगा। वेद विशिष्ट अध्ययन जो है वो विधेय हो जाएगा। माने प्रमाणांतरेण अज्ञातः अर्थः एव विधेयः भवति। तो बहु उदाहरणं तत्र दत्तं वर्तते न काव्यप्रकाशे, दधना जुहोति। तो दधना जुहोति यत्र दधि पदार्थः अपि हवनोपकरणत्वेन पूर्वतः एव प्राप्तः। एवं जुहोति इत्यत्र हवनम् अपि अन्यतः एव सिद्धं। तो दधनः यत्र करणत्वं यत् वर्तते तृतीया बुद्ध्यं, तो करणत्वम् एव तत्र विधीयते कि करणता, दधि की करणता कहीं किसी इस वाक्य के पहले बताई नहीं। तो ये उद्देश्य विधेय है। अत्र प्रजा पदार्थः उद्देश्यभूतः वर्तते। तत्र विधेयता वर्तते कि कीदृश्यः प्रजाः कृताः, तो मंदोत्कंठाः। तो मंदा उत्कंठा यासां प्रजा शब्दः स्त्रीलिंगे अस्ति। तो मंदाः उत्कंठाः यासां ताः मंदोत्कंठाः कृताः। अत्र विधेयं किं वर्तते? प्रजाः उद्देश्यभूताः, प्रजासु उत्कंठा अपि आसीत् पूर्वतः एव।
किंतु उत्कंठायां मंदताया वर्तते। तो मंदताया एव अत्र अस्ति विधेयांशः कि प्रजाएं पहले उत्कंठित रहती थी दिलीप के दर्शन के लिए, तो प्रजाओं में दिलीप के दर्शन के प्रति उत्कंठा थी, पूर्व से थी, प्रजाएं भी पहले से थी। और जब रघु राजा हो गए तो रघु राजा ने क्या किया कि मंदता जो थी, उत्कंठा जो प्रजाओं में थी दिलीप के प्रति, उसको मंद कर दिया। उसमें मंदता, पूर्वम तीव्रा उत्कंठा आसीत्, तीव्रता था आसीत् उत्कंठायां। तर्हि अस्माकं राजा दिलीपः को गच्छति, दिलीपस्य दर्शनं प्राप्नुमः, अद्य अस्माकं दिनं मंगलमयं जातं, दिलीपः दृष्टः, तर्हि दिलीपं प्रति उत्कंठिताः प्रजाः भवन्ति स्म। किंतु इदानीं रघु राजा जाता है, तो रघु यदा राजा संपन्नः तर्हि उत्कंठा तो दिलीपं प्रत्यपि आसीत् एव प्रजानां, किंतु उत्कंठायां मंदता जाता। और मंदता केन कृता? तो रघुना कृता। तो तेन रघुना प्रजागतायां उत्कंठायां मंदता जनिता। क्री धातोः अर्थः भवति उत्पत्त्यनुकूलः व्यापारः व्याकरणमते। नैयायिकानां मते तो यत्नः अस्ति, किंतु एते खण्डयन्ति क्रियो कर्मकता पत्तेः न यत्नो अर्थयिष्यते इत्यादि। तो नैयायिकानां मते क्री धातोः अर्थः भवति यत्नः। यह यत्नः वर्तते एकः गुणः, आत्मनः गुणः वर्तते नैयायिकानां मते। तो उत्पत्ति अनुकूलः व्यापारः। तो रघु निष्ठः यः व्यापारः अस्ति, तेन व्यापारेण जन्याजा उत्पत्तिः अस्ति, तस्याः उत्पत्तेः आश्रयः अत्र वर्तते मंदता। उत्कंठा मंदतायाः उत्पत्तिः जाता। तो तेन रघुना प्रजाः मंदोत्कंठाः कृताः। कथं कृताः? अत्र हेतुः दीयते उत्कंठायाः मंदतायाः उत्पत्तौ कारणम् उच्यते गुणाधिकतया। तो गुणानाम् अधिकतया यावन्तः गुणाः दिलीपे आसन् ततोपि अधिकाः गुणाः रघौ आसन्। तो गुणानाम् अधिकता यत्र भवति तं पदार्थं प्रति उत्कंठा अधिका भवति। यदि स्वर्णं लभ्यते तर्हि स्वर्णं प्रति उत्कंठा भवति। यदि हीरकं लभ्यते ततोपि पूर्वस्मिन् पदार्थे उत्कंठा मंदा भवति, हीरके भवति। एवं पारस्परस्तरः यः भवति, चिंतामणिः यदि लभ्यते, चिंतामणिः यः केवलं चिन्तनं भवति, एतद् भवतु, अत्र उर्वशी आगच्छति, झटिति चिंतामणिः कल्पवृक्षः उपस्थापयति, तर्हि चिंतामणेः कृते उत्कंठा भवति। तो पूर्व पदार्थं प्रति उत्कंठा नाम औत्सुक्यम्। औत्सुक्यं भवति, एतत् कथं भवति, एतत् कथं लभेय इत्यादि भवति। तो यावन्तः गुणाः रघौ आसन्, तेषां गुणानां तावतां गुणानाम् अधिकत्वेन प्रजाः मंदोत्कंठाः कृताः। तो कुत्र मंदोत्कंठाः? उत्कंठायाः कं प्रति? उत्कंठायाः विषयः कः? उत्कंठाया भवति उत्सुकता। तो यस्य औत्सुक्यं भवति स एव तस्य विषयः, यस्य ज्ञानं भवति स एव ज्ञानस्य विषयः भवति। घटस्य ज्ञानं भवति तो ज्ञानस्य विषयः भवति घटः एव। तर्हि गुरोः उत्कंठा भवति,
तो गुरौ उत्कंठा, तो गुरु विषया, अत्र विषय सप्तमी स्वीकरणीया कि गुरु विषया जा उत्कंठा आसीत् तत्र मंदता संपादिता आसादिता। तर्हि पुनः अत्र उपमा आगता। तेन इत्यस्य उपमानं वर्तते फलेन। फलसदृशः वर्तते राजा रघुः। तो कस्य फलेन? तो सहकारस्य फलेन। सहकारः भवति आम्र विशेषः, सामान्य आम्र न। सहकारोति सौरभ, सेंटेड मैंगो है जो सुगंध निकलती है उससे। तो सहकारस्य अति सौरभस्य आम्रस्य यत् फलं भवति, हाँ जो होगा सुगंध से तो खींच लेता है, नाक ऐसे से होने लगता है, तो पूर्वं सहकारे किं भवति? पुष्पोद्गमः भवति, मंजर्याः उद्गमः भवति, पुष्पाणाम् उद्गमः। तो यदा मंजरी आगच्छति तदा प्रजानाम् उत्कण्ठा वर्धते, कीदृश्यः मंजर्यः सन्ति। तो पुष्पोद्गमः अस्ति, तो पुष्पोद्गमे प्रजानाम् उत्कण्ठा भवति। पुष्पोद्गमः अर्थात पुष्पाणि यानि सन्ति आम्रस्य सहकारस्य अतीव रमणीयानि, तो तत्र उत्कण्ठा आसीत् भवति। किन्तु यदा तस्मिन् आम्रफलम् उत्पद्यते तदा पुष्पोद्गमे प्रजाः मन्दोत्कण्ठाः कृताः भवन्ति। पुष्पोद्गमं प्रति उत्कण्ठा न्यूना भवति, यतोहि फलमेव लब्धं, पुष्पं तु तत्र कारणं वर्तते। तो कारणे लब्धे सति, कार्ये लब्धे, फले लब्धे सति कारणं प्रति उत्कण्ठा न्यूना भवति। अधिकं पठेयम् एवं वैदुष्यं प्रापणीयम् एवं करणीयं, तर्हि अत्र उत्कण्ठा भवति, पठनीयं। किन्तु यदा वृत्तिः लभ्यते तदा फलं तो लब्धम्, अब किमर्थम् अध्येयं, किमर्थं किं करणीयं, तो मन्दोत्कण्ठा तत्र वयं सर्वे भवामः। तो पुष्पोद्गम अत्र सप्तमी अस्ति। पुष्पाणाम् उद्गमः, पुष्पोद्गमः तस्मिन् पुष्पोद्गमे, तो एकारः वर्तते, लोपः अस्ति, रसलोपः शाकल्यस्य इति, लोपः शाकल्यस्य इति वैकल्पिकः लोपः यत्र। हाँ, शाकल्य ऋषि मते अस्ति, किन्तु उभयत्र माने वो पाणिनेः अपि सम्मतः एष पक्षः। तो पुष्पोद्गमे सहकारस्य फलेन पुष्पोद्गमे यथा प्रजाः मन्दोत्कण्ठाः कृताः भवन्ति, तथैव तेन गुणाधिकतया गुरौ मन्दोत्कण्ठा। तो मन्दोत्कण्ठाः या वर्तते, तो उत्कण्ठायाः मान्द्यं यत् वर्तते तत्र कारणं गुणाधिकता। तो गुणाधिकतया इति अत्रापि अन्वेति, यतोहि पुष्पोद्गमे यावन्तः गुणाः भवन्ति ततोऽधिकाः गुणाः फले भवन्ति। तो फले भवन्ति, तो गुणाधिकतया इत्यत्र उभयत्र अन्वयः अत्र अस्ति। एवं खण्डशः यदि वाक्यम् इदं क्रियते तर्हि किं भवति? दिलीपः पुष्पोद्गमः इव आसीत्, रघुः फलमिव अभवत्। आसीत्, तो रघु फलमिव आसीत् कह देते हैं,
लेकिन अब ऐसे में उपमा दोष कुछ गिनाते हैं लोग, लेकिन ऐसा करेंगे तो मत, क्योंकि काल भेद हो जा रहा है। उसमें जो है वो जो है भूतकालिक क्रिया है होती है, इसमें हो जाती है उपमान में वर्तमान कालिक क्रिया। लेकिन खैर वो कालांश की गणना हम नहीं करके क्रियांश की गणना या क्रिया रूप साधारण धर्म अथवा गुण रूप साधारण धर्म अथवा शब्द रूप साधारण धर्म तमेव गृहीत्वा तथा एवं कुर्मः। तर्हि कृताः जनिताः संपादिताः केन कृताः तत्तेन कृताः तेन रघुना कृताः काः कृताः। यदि प्रश्न करें हम समझे कि मतलब प्रजा है इसलिए हम काह बोल दिए, लेकिन सामान्य में यदि प्रश्न किए करें तो नपुंसक में प्रश्न करेंगे, कहाँ किम कृतम या कानि कृतानि, तो सामान्य नपुंसकम। उत्तरस्तु भविष्यति, तत्र स्त्री भविष्यति पुरुषः भविष्यति नपुंसकम किमपि भविष्यति। तर्हि अत्र तथैवास्ति युव शब्दः अस्ति, तद् स एव सादृश्यबोधकः युव शब्दः। फलस्यापि न्यायनये सादृश्ये अन्वयः भविष्यति और सादृश्यस्य आश्रयतया तत्र तत्पदार्थे रघो भविष्यति। तब फल निरूपित सादृश्यवान अस्ति रघु एवं च पुष्पोद्गम निरूपित सादृश्य भगवान अस्ति दिलीप। हाँ नहीं हाँ दिलीप और रघु शब्द। पुनः अत्र कर्तृवाच्यम तो अस्ति, तो कर्तृवाच्यम यदि वर्तते तर्हि कर्मणि कथं कर्तव्यम् एतत्, तो तेन इति कर्तृपदम् अस्ति, तत्र कः किं भविष्यति? तेन इति तु कर्मवाच्यं सः कृतवान् तर्हि कर्मणि प्रथमा आसीत्, इदानीं द्वितीया भवेत्। प्रजाम् इति एकवचनं कथं क्रियते? वचनस्य तदेव, किन्तु विभक्ति परिवर्तिता। स्वरूप जो है जो हाँ तस्सह पुष्पोद्गमे सहकारस्य फलम इव, यहाँ भी बदलेगा ना, विशेषण है तो फलम इव गुणाधिकतया प्रजाः मंदोत्कंठाः कृतवान् मंदोत्कंठाः कृतवान्। हाँ हाँ तर्हि अयं श्लोकः एतावदेव भवतु। तो मंदोत्कंठाः कृतास्तेन गुणाधिकतया फलेन सकारस्य पुष्पोद्गममिव प्रजाः। अत्र मल्लिनाथ लिखति यत् एकः नियमः अस्ति न, एक संबंधी दर्शनम् अपर संबंधिनं स्मरणम्। तेन व्यंग्यं वस्तु व्यंग्यं भवति कि प्रजाः दिलीपं स्मरन्ति स्म। रघोः दर्शनेन रघौ वर्तते गुणाधिक्यम्, उत्कर्षः अस्ति, रघौ अस्ति उत्कर्षः अस्ति। तो उत्कर्षः जब भवति स उत्कर्षः कमपि प्रतियोगिनम् अपेक्षते, कस्मात् उत्कृष्टः
तर्हि रघौ उत्कर्ष गुणाधिक्य ज्ञानेन कुत्र गुणानां न्यूनता आसीत् इति दिलीपस्य स्मरणं भवति। तो इदानीं किं जातं, दिलीपः प्रजानां स्मृति विषयः आसीत्, एवं अयं तु वर्तमानः प्रत्यक्ष विषयः आसीत्। तो रघौ प्रत्यक्ष विषयता अस्ति, दिलीपे स्मृति विषयता माने परोक्ष विषयता वर्तते। अत्र अलङ्कारः कः, अत्र व्यतिरेकः कर्तुं शक्यते। यतो हि गुणानाम् उत्कर्षः यत्र अस्ति तत्र ततः अपकर्षः आसीत्। तो गुणाधिकता धर्मः उपमेये रघौ अस्ति, स तु उक्तः अस्ति, किन्तु उपमानगतः अपकर्षः यः अस्ति स उक्तः नास्ति, अपि तु अर्थात् प्रतीयते, आर्थिकः अर्थः, तो अर्थात् स प्रतीयते। स व्यतिरेकः अत्र वाच्यः अस्ति, व्यतिरेकः वाच्यालङ्कारः अस्ति। यतो हि गुणानाम् आधिक्यम् अत्र अधिक शब्देन यह प्रतिपादितम्। एवं उपमालङ्कारः यः अस्ति स च वर्तते। अस्तु, अस्य श्लोकस्य विचारं परित्यज्य अग्रे गच्छामः। इदानीं कः भविष्यति, त्रयः एव श्लोकाः दत्ताः सन्ति, हैं? अच्छा, और आप टाइम बता दीजिए तो हम रुक जाएंगे। ये तो करेंगे ही। और यहाँ तो नय विद्भिर्नवेरागी सदसच्चोपदर्शितं पूर्व एवा भवत्पक्षः तस्मिन्नाभवदुत्तरः। तो नयविद्भिर्नव्येराजी सदसच्चोपदर्शितं पूर्व एवा भवत्पक्षः तस्मिन्नाभवदुत्तरः। तो नयविद्भिः, नवे राज्ञी, तो नयविधि तृतीया बहुवचनान्तं, नवे प्रथम सप्तमी बहुवचनान्तं, राज्ञी अथवा राज्ञी सप्तमी बहुवचनान्तं, सत असत प्रथमान्तं, सत असत च उपदर्शितं। पूर्वः एव अभवत् पक्षः, तस्मिन् न अभवत्, तस्मिन् न अभवत् उत्तरः। अत्र क्रियाद्वयं वर्तते, तेन वाक्यद्वयम् अस्ति। एका क्रिया अस्ति उत्तरार्धे अभवत् इति तु स्पष्टम्, पुनः उपदर्शितम् इति पुनः तव प्रत्ययान्तम् अस्ति एतत्। तर्हि उपदर्शितं सामीप्येन दर्शितं, दृशिर्प्रेक्षणे धातुः अस्ति, चक्षुषा चाक्षुष ज्ञानार्थकः अयम् अस्ति। तत्सामीप्येन दर्शितम्, अयं प्रयोगः वर्तते निजन्ता। धातु भवति न, अनिजन्तः भवति, निजन्तः भवति, प्रेरणार्थकः भवति, अप्रेरणार्थकः। यथा एवं उच्यते सः स सत् पश्यति, और तम कश्चित दर्शयितुं प्रेरयति। कोई व्यक्ति सत को देख रहा और कोई दूसरा
उस कर्ता को प्रेरित कर रहा है कि तुम दिखाओ। तो एक होता है प्रेरक कर्ता जो प्रेरणा देता है, और एक है जिसको प्रेरित किया जाएगा वो प्रयोजी, कि आप पढ़ रहे हैं और आपको यदि कोई प्रेरणा दे रहा है पढ़ने के लिए तो वो हो जाएगा प्रेरक प्रयोजक, और आप हो जाएंगे प्रयोज्य। तो प्रयोज्य कर्ता होता है, उसकी क्रिया रहती है प्रायः अनंतावस्था में, चुरादीगण को छोड़कर, और हमारे अनंतावस्था में कहिए ये होती है। तो सह सत पश्यति, और पुनः दृश्य धातु से कर देंगे फिर निच प्रत्यय, तो दर्शी हो जाएगा और रूप चलेगा दर्शयति। तो सत दर्शयति, और यदि हम कर दें तो प्रत्यय वाला कि तेना सत दृष्टम, तेना सत दृष्टम, तेना सत दृष्टम, और अन्येन द्रष्टुम प्रेरितम, तो अन्येन सत दर्शितम एव। तो अत्र अस्ति उपदर्शितम बोधितम, बताया गया। केन बोधितम, तो नयविद्भिः, नयः वर्तते नीति शास्त्रम, नीति व्यवहार शास्त्रम आचार शास्त्रम, प्रायेण राज्ञां ये आचाराः भवन्ति व्यवहारा। तो नयम विदन्ति इति नयविदः, विद धातुः अस्ति, प्रत्ययः अस्ति, तो नयविद्भिः नीतिज्ञैः उपदर्शितम प्रदर्शितम बोधितम। कस्मिन् बोधितम, कम उद्दिश्य बोधितम, तर्हि अस्ति तत्र राज्ञी, तस्मिन् राज्ञी, तस्मिन् तस्मिन् रघौ, तो तस्मिन् रघौ विषये, विषय सप्तमी इति लिखति, अर्थात भावं वदति तम अधिकृत्य, जे नीति वेत्तारः आसन् ते रघुम् अधिकृत्य नीतिशास्त्राणां व्याख्यानं तत्र कृतवन्तः। वस्तुतः रघु सर्वं जानाति, किन्तु तम अधिकृत्य कविः वक्तुम् इच्छति यत् नीतिज्ञः स तु आसीदेव, किन्तु तम निमित्तीकृत्य तत्र नीतिविदः ये आसन् तो नीतिशास्त्रं प्रदर्शितवन्तः कि नीतिशास्त्रम् एतदस्ति। वस्तुतः गुरुतः अध्येयमेव, बृहस्पतिः अपि यदि भवति तर्हि गुरुवचनादेव अध्ययनस्य परंपरा, माने शास्त्रसम्मता परंपरा आसीत्। अतएव रामोऽपि गुरुगृहं गतवान् अध्येतुं, तथैव राजा रघुः अपि नीतिविद्भ्यः नीतिवेत्तृभ्यः नीतिविद्यां प्राप्तवान्, और नीति विद्या या आसीत् सा प्रदर्शिता नीतिवत्। तो तस्मिन् नवे राज्ञी तत्र प्रदर्शनस्य आवश्यकता किम् अस्ति, कारणं किं वर्तते, तो नवत्वं, राजनी नवत्वं वर्तते। तो यः राजा नवः वर्तते तत्र नवे राजनी यौवनम् अपि भवति। यद्यपि रघौ यौवनदोषः न सम्भवति, किन्तु सामान्येन नीति वर्तते तत् यौवने बुद्धि कलुषिता भवति, तत्र सुज्ञासोपदेशः अधीतः एव भवद्भिः। तो नवत्वं वर्तते, तस्मात् कारणात् नीतिशास्त्रं तैः उपदर्शितम्। तो किं किं नयविद्भिः दर्शितं, तो सत् दर्शितं, कि सद्व्यवहारः किम् अस्ति, असद्व्यवहारश्च किम् अस्ति।
यदि भवान् राजा अस्ति तो युद्धं तु कर्तव्यमेव, तत्र धर्म युद्धं कर्तव्यं, न तु अधर्म युद्धं, छल युद्धं, कूट युद्धं न कर्तव्यं। तो एतद् भवति धर्म युद्धं और एतद् भवति अधर्म युद्धम्। अयं भवति नयः, अयं भवति अनयः इति नीतिविदः सर्वान् विषयान् तत्समक्षम् उपदर्शितवन्तः, प्रदर्शितवन्तः। यथा आपणिकः कश्चित् प्रदर्शयति, एतत् सत् अस्ति, अस्य मूल्यम् एतावत् वर्तते, अस्य मूल्यम् एतावत् वर्तते, इदं वर्तते, इदं वर्तते। तो इदमेव तैः दर्शितं, न तैः उक्तं यत् किं त्वया एतत् करणीयम् अथवा त्वया एतत् करणीयम्। यथा आपणिकः वदति एतत् क्रेतव्यम् अथवा न क्रेतव्यम्। यदि काचन साटी एक शतस्य अस्ति और यदि तत्रैव रतिः भवति तर्हि वदति 1000 रूप्यपरिमिता एषा वर्तते, तो तत्रैव तथा एवं भवति। तो तद्वत् एते नीतिविदः गुरवः आसन्। ते गुरवः स्वयं जानन्ति शिष्यः मदीयः कीदृशः वर्तते, तस्मै कथनीयं नास्ति यत् त्वया सद् आश्रयणीयम् अथवा त्वया असद् आश्रयणीयम् इति कथनीयं नास्ति, केवलं प्रदर्शनमात्रं कृतम्, उपदर्शितम्। तर्हि रघुना किं कृतम्? उभयं दत्तम्, एष धर्मः, एषो धर्मः, तो एवम् उक्तम्। तर्हि कथयति तस्मिन् रघौ राज्ञी रघौ पूर्वः एव पक्षः भवत्, पूर्व एव पक्षः भवत्। हाँ, तो पूर्वः पक्षः, पक्ष शब्दः अत्र अनेकार्थकः वर्तते। पंख इत्यपि भवति, पक्षः भवति, सहायः अपि भवति, सहायकः अपि भवति। एवं शास्त्रेषु भी भवति न पूर्वपक्षः उत्तरपक्षः। तो पूर्वपक्षः यः भवति स भवति खण्डनीयः और उत्तरपक्षः यः भवति स स्वीकरणीयः भवति, स्वीकरणीयः भवति। तत् कश्चित् विद्वान् यदि वेदांत शास्त्रस्य पूर्वपक्षम् अधीतवान् कि पूर्वपक्षम् एव मह्यं रोचते, उत्तरपक्षः नास्ति समीचीनः, तर्हि तु तस्य निंदा भवेत् न, अरे अयं तु पूर्वपक्षः अस्ति, अयं तु खण्डनीयः वर्तते। तो उत्तरपक्षे एव तत्र भवति प्रीतिः। सर्वत्र लोके लोकव्यवहारे सर्वत्र यत्र विचाराः भवन्ति, डिबेट् भवति, तत्र पूर्वपक्षं कश्चित् उपस्थापयति, कश्चित् अपरपक्षं उत्तरपक्षं। तो उत्तरपक्षे एव निर्णयः भवति, अतः उत्तरपक्षः एव सर्वसम्मतः भवति। किंतु रघौ तु एतद् विपरीतं जातम्। पूर्व पक्ष ही इनको अच्छा लग गया, पूर्व पक्ष लग गया अच्छा, तो पूर्व पक्ष ही अब इनको अच्छा लग गया। हम सब अंतिम में ही। तो पूर्व एव पक्षः, पूर्व एव पक्षः भवति, उत्तरः न भवति, तो विरोधः प्रतीयते न। अयं तु दोषः वर्तते, पूर्वपक्षः स्वीकरणीयः, उत्तरपक्षः त्याज्यः। तर्हि अत्र विरोधः प्रतीयते, तो विरोधस्तु नास्ति, विरोधः न भवति, विरोधाभासः वक्तुं शक्यते। और विरोधाभासः अपि स वर्तते, स वाच्यः नास्ति, व्यङ्ग्यः अस्ति। विरोधाभासध्वनिः वक्तुं शक्यते। विरोधाभासालङ्कारः यः भवति, तद् विरोधः तु नाम अस्ति तस्य, लेकिन किन्तु अस्माभिः विरोधाभास उच्यते, किन्तु नाम वर्तते अलङ्कारशास्त्रे विरोधः। विरोधः सो विरोधो, विरोधेपि विरुद्धत्वेन यद्वचः, स विरोधः अस्ति, किन्तु अस्ति वस्तुतः विरोधाभासः अस्ति। तर्हि स अलङ्कारः
अलङ्काराणां द्वयी गति भवति, वाच्य दशा भवति एवं व्यङ्ग्य दशा भवति न सर्वे अलङ्काराः प्रायेण ध्वनिरूपा व्यङ्ग्यरूपा अपि भवन्ति एवं च वाच्यरूपा। तर्हि यत्र विरोधाभासः ध्वनिरूपेण स्वीकार्यः अथवा विरोधाभासः यः वर्तते स वाच्यालङ्काररूपेण स्वीकार्यः। तो वाच्यता अस्य तत्र भवति यत्र तस्य वाचकः शब्दः भवति। वाचकः शब्दः भवति, तो वाचकः शब्दः तस्य अपि शब्दः उच्यते। यथा विन्ध्याटवी वर्णने अस्ति न पुष्पवत्यपि पवित्रा, तो पुष्प शब्दस्य अपरः अर्थः क्रियते तो रजस्वला सत्यपि सा पवित्रा कथं भवति तदानीं। और यदा पुष्प शब्दस्य अपरः अर्थः क्रियते यत् कुसुमवती आसीत् पुष्पाणि आसन् तदा तो अपि शब्दः तत्र प्रयुक्तः वर्तते। तो ध्वन्यालोके विरोधाभास ध्वनि प्रकरणं यत् वर्तते उन्नतः प्रोल्लशद्धारः काला गुरुमरीमशः पयोधर भरं दृष्ट्वा क्या है पयोधर भरः तस्य कम्नचक्रे अभिलाषः। तो एता व्यङ्ग्यः अस्ति, तथैव अत्र अस्ति विरोधाभासालङ्कारः। विरोधः वस्तुतः नास्ति, पक्षशब्दस्य अपरः अर्थः क्रियते सहायः। तो सत् यत् आसीत् स एव पक्षः अभवत्, सत् पदार्थः एव पक्षः अभवत् माने स एव तस्य वही दे दीजिए, लेकिन बिना चीनी का होगा वही देंगे और इसको छोड़ भी रहे। स एव पक्ष सहायक भवत्, अर्थात सत् अपि श्रुतवान् असत् अपि श्रुतवान्, किंतु तस्य स्वाभाविकी प्रवृत्ति सति भवत्, सति अभवत्, असति न अभवत्। तो उत्तरः यः वर्तते असत् पक्षः असत् सहायः न अभवत्, सदैव सहायः अभवत् इति अनेन प्रतिपादितम्। ज्ञातं तो ज्ञातव्यं तु उभयं, सत् कः अस्ति, सत् किम् अस्ति, असत् किम् अस्ति, ज्ञानं तु भवेदेव न। राजा यदि असत् पदार्थ को नहीं जाने, अपराध क्या होता है तो अपराध को न जाने, चोरी क्या होता है, चोरी कला को न जाने तो चोर को पकड़ेगा कैसे दंड देगा। तो एवं ज्ञातव्यं सर्वं, ज्ञाने वस्तुतः धर्मः अधर्मः नास्ति, करणे अस्ति। महाभाष्ये उक्तः वर्तते न कि यत् शास्त्र पूर्वके प्रयोगे धर्म, प्रयोग करने धर्म, पापानां ज्ञाने अधर्मः न भवति। पापानां ज्ञाने अयं पापी अस्ति तो अहं ज्ञातवान् कि यत् मिथ्या न वक्तव्यं, वधः न कर्तव्यः, अस्य वधः एवं भवितुम् अर्हति, तर्हि वधस्य ज्ञानं तु वर्तते, किन्तु वधः अस्माभिः न कृतः तो पापं न भवति। किन्तु पुण्य माने ये सन्तः पदार्थाः सन्ति तेषां चिन्तनेन पुण्यं तु भवितुम् अर्हति। यदि सूक्ष्मतया विचारयामः तर्हि तेषां पुण्यं भवति और तेषां करणे तु अधिकः धर्मः उत्पद्यते। अतः महाकवि कालिदासः एतदेव अत्र बोधयितुम् इच्छति यत् राजा कुलक्रमागतः अस्ति, रघुवंशजः अस्ति, स सर्वं परंपरया जानाति, तथापि या परंपरा वर्तते पुरातनी कि गुरुभिः शास्त्रं श्रोतव्यं, तो नयविद्भ्यः स शास्त्राणि श्रुतवान् और नयविदः अपि केवलं शास्त्रे वर्तमानान् विषयान् प्रदर्शितवन्तः, बोधितवन्तः। तत्रापि दृशधातुः अस्ति, तेन प्रतीयते यत् दर्शितवन्तः, प्रत्यक्षीकृतवन्तः। तो नई विदाम एतद् वर्तते महात्म्यम। पढ़ाने वाले की ये कला है कि जो परोक्ष भी अर्थ है उसको इस ढंग से पढ़ाया कि लगा सामने आकर खड़ा हो गया। तो नयविद भी उपदर्शितम, इसलिए दृश्य धातु से ये भी व्यंग्य है कि प्रत्यक्षी का कारितम सत् असत् किम अस्ति। तस्तु तर्हि तो नयविद्भिर्नवे राज्ञीं
सदसत्योपदर्शितं पूर्वया प्रत्यक्ष तस्मिन्नावदुत्तरः। महता समारंभेन गुरुभिः अपाठि मन्ये अस्मिन् सत्रे त्रयः श्लोकाः श्रीमद्भिः अबोधिसत। समीपि श्लोका ये श्लोकाः अध्यापिषत तेपि समीपि श्लोकाः मन्ये अस्माकं कृते कल्याणप्रदाः सन्ति, सम्यक्तया अवबोधितवन्तः सन्ति।